ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवभूतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूवते धनुः। शिवा शरव्याया तपतया नो रुद्रमृडया। या ते रुद्र शिवा तनूरघोर पापकाशिने। तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः। या निशं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवां गिरिरतां गुरुमाहि गुंसे पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छापदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक्। अहिगुंस्य सर्वा जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रस्व मङ्गलः। ये चेमागुं रुद्र अभितो दिक्षु कृता सहस्रशो वैशागुं हेण धीमहे। असव्यो वसत्पतिनीलः ग्रीवो विलोहितः। उदैनं गोपा अदृशन्नदृशन्नुदहाज्यः। उदैनं विश्वा भूतानि सदृष्टो मृडयाति नः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अधो ये अस्य सत्त्वादोहन्तेभ्यो करं नमः। प्रमुञ्च धन्वनस्वमुभयोराप्नियोज्या। याश्च ते हस्तयिषवः परादा भगवो वप। अवतत्यधनुस्वगुं सहस्राक्षशते सुधे। निषेर्यशल्याधामुखा शिवो नः सुमना भव। विच्छं धनः कपद्दिनो विशल्यो बाणवागुम्भुता। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मीढुस्तमहस्ते बभूवते धनुः। तदास्मात् विश्वतः समयक्ष्मया परिभुजा। नमस्ते अस्वायुधायानातताय विष्णवे। उभाभ्यामुदते नमो बाहुभ्यास्तव धन्वने। परिते धन्वनो हेतिरस्मात् वृणक्तु विश्वतः। अथो ययिषुजस्तवारे अस्मन्निधेहितम्। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकार्तिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सस्पिञ्जराय त्रिषेमते पधीनां पतये नमो नमो बह्लुषाय व्याधिनिर्माणां पतये नमो नमो हरिकेशायोपवीरिणे पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः। सूताय हन्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमः। भुच्चैर्घोषाय क्रन्दयते पथीनां पतये नमो नमः। कृष्णवीराय धावते सत्त्वनां पतये नमः। नमः सहमानाय निन्ध्याधिन व्याधिनीनां पतये नमो नमः। ककुभाय निषङ्गिणे तेनानां पतये नमो नमो। निषङ्गिणैषु धीमते तस्कराणां पतये नमो नमो। वञ्च वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः शिवाभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो नमो शिवभ्यो नक्तं शरभ्य प्रकृन्तानां पतये नमो नमः गुष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः यिषुमभ्यो धन्वाभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छभ्यो विसुधभ्यश्च वो नमो नमो छभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठभ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आभ्याधिनेभ्यो विरुध्यन्तेभ्यश्च वो नमो नमः पुगणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयम्भ्यः स्वनेभ्यश्च वो नमो नमः श्वभ्यः स्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मीनस्तमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वश्येयसे च नमो वृद्धाय च संवध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्रियाय च शीघ्राय च नमः पूर्ण्याय चावस्वन्याय च नमः स्रोतस्याय च वेद्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चासुरथाय च नमः सूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च धनञ्जयाय च नमो विष्णवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कात्याय। सूपाय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईर्ध्याय च तत्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च। ॐ हर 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 हर। ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तेज्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च भेर्याय च नमः शिखत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपद्याय च नमः किगुंशिलाय च शयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च घृत्याय च नमः सल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः वागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमः पूर्ण्याय च शून्याय च नमः पर्ण्याय च पर्णसद्याय च नमो पघुरमाणाय च विघ्नते च नमः आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आनिभक्तेभ्यः द्रागे अन्धसत्पते दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माधेर्मारोमो येषां किञ्चनाममत् या ते रुद्र शिवा तनु शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे हिमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनोमयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमनुगायजे पिता तदस्याम तव रुद्र प्रणीतो मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररेषः मानस्थोकेतनये मान आयुषि मानो गोषु मानो हस्येषु रेषः वीरान्मानो रुद्रभावितो वधे हरिष्मन्तो नमसा विधेमते आराते घोषभूतपूरुषघ्ने क्षयद्वीराय सुम्नमस्वेते अस्तु रक्षा च नो अधि च देव भ्रूध्यधा च न शर्म यच्छद्विबर्हाः स्तुहि श्रुतं गत्तसदं युवानं मृगन्न भीममुपहत्वमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतृणक्तु परिद्वेषस्य दुर्मतिरघायोः। अवस्थिरा मघवध्यस्तनुष्वमेध्व शोकाय तनयाय मृडया मेढस्तम शिवतम शिवो नः सुमना भव परमे वृक्षायुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहे विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रधा।